शिवशक्त्या युक्ता यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि स्तोतुं वा कथमकृतपुण्यः प्रभवति तनियां सुव चरणपङ्के रुञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहतीनं शौरिः कथमपि सहस्रेण शिरसा हरः संशुद्धैनं भजति भसितो धूलनविधिम् अविद्याना तिमिरामिहिरद्वीपनगरी ई जडाना चैतन्यस्तवका मकरन्दश्रुतिचरी ई दरित्राणा चिन्ता मणिगुणनिका जन्मजलधो निमग्ना दंष्ट्रा वराहस्य भवति ई पाणिभ्याम् अभयवरदो दैवगणः त्वमेका नैवासी प्रकटितवरा भीत्या अभिनया भया प्रातुं दातुं फलमपि च शरण्ये लोकाना तव हि चरणदेव निपुणौ हरिस्त्वां आराध्या प्रणतजनसौभाग्या जननी पुरा नारी नारीभूत्वा पुररिपुमपि क्षोभमनयत् स्मरो पित्वा नत्वां रतिनयनलेहेन वपुषा मुनीनाम् अप्यन्तः प्रभवति मो धनुः पुष्पं मोर्वी मधुकरमयी पञ्चविशिकाः वसन्तः सामन्तो मनयमरुदा यो धनरतः तथाप्येकः सर्वं हिमगिरिसुते कमपि कनकाञ्ची नामा करिकलभकुम्भस्तनका परिक्षीणा मध्ये परिणत वदना धनुर्पाण करतलै पुरस्ता दास्तं पुरमपितुराह पुरुषिकधा सिन्धोर्वाध्ये सुरमिटपि गृहे शिवाकारे मा चे पारामाशिवा पर्यङ्कनिलया भजाति त्वां धन्याः चिदानन्द लहरी